अथ मन्त्रमहार्णवे करिष्ये काल ॐ काल्यै नमः ॐ कपालिन्यै नमः ॐ कान्तायै नमः ॐ कामदायै नमः ॐ कामसुन्दर्यै नमः ॐ कालरात्र्यै नमः ॐ कालिकायै नमः ॐ कालभैरवपूजितायै नमः ॐ कुरुकुल्लायै नमः ॐ काबिन्यै नमः ॐ कमनीयस्वभाविन्यै नमः ॐ कुलीनायै नमः ॐ कलकर्त्र्यै नमः ॐ कुलवर्त्मप्रकाशिन्यै नमः ॐ कस्तूरिरसनीलायै नमः ॐ काम्यायै नमः ॐ कामस्वरूपिण्यै नमः ॐ ककारवर्णनिलयायै नमः ॐ कामधेनवे नमः ॐ करालिकायै नमः ॐ कुलकान्तायै नमः ॐ करालास्यायै नमः ॐ कामार्तायै नमः ॐ कलावत्यै नमः ॐ कृशोदर्यै नमः ॐ कामाख्यायै नमः ॐ कौमार्यै नमः ॐ कुलपालिन्यै नमः ॐ कुलजायै नमः ॐ कुलकन्यायै नमः ॐ कलहायै नमः ॐ कुलपूजितायै नमः ॐ कामेश्वर्यै नमः ॐ कामकान्ताय नमः ॐ कुञ्जरेश्वरगामिन्यै नमः ॐ कामदात्र्यै नमः ॐ कामहन्त्र्यै नमः ॐ कृष्णायै नमः ॐ कपर्द्विन्यै नमः ॐ कुमुदायै नमः ॐ कृष्णदेहायै नमः ॐ कालिन्द्यै नमः ॐ कुलपूजितायै नमः ॐ काश्यप्यै नमः ॐ कृष्णमातायै नमः ॐ कुलिशाङ्ग्यै नमः ॐ कलायै नमः ॐ क्रीं रूपायै नमः ॐ कुलगम्यायै नमः ॐ कमलायै नमः ॐ कृष्णपूजितायै नमः ॐ कृशाङ्ग्यै नमः ॐ किन्नर्यै नमः ॐ कर्त्र्यै नमः ॐ कलकण्ठ्यै नमः ॐ कार्तिक्यै नमः ॐ कम्बुकण्ठ्यै नमः ॐ कौलिन्यै नमः ॐ कुमुदायै नमः ॐ कामजीविन्यै नमः ॐ कुलस्त्र्यै नमः ॐ कीर्तिकायै नमः ॐ कृत्यायै नमः ॐ कीर्त्यै नमः ॐ कुलपालिकायै नमः ॐ कामदेवकलायै नमः ॐ कल्पलतायै नमः ॐ कामाङ्गवर्धिन्यै नमः ॐ कुन्तायै नमः ॐ कुमुदप्रीतायै नमः ॐ कदम्बकुसुमोत्सुकायै नमः ஓம் காதம்பி நம கமலி நம கிருஷ்ணாந்திரி நம ஓம் குமாரி பூஜன ஓம் குமாரி குமீகணோ நம ஓம் குமாரி குமீரஞ்சாயை நம குமீவிரிணியை நம ஓம் கை நம கமனீய ॐ कामशास्त्रविशारदायै नमः ॐ कपालकट्वाङ्गधरायै नमः ॐ कालभैरवरूपिण्यै नमः ॐ कोटर्यै नमः ॐ कोटराक्ष्यै नमः ॐ काश्यै नमः ॐ कैलासवासिन्यै नमः ॐ कात्यायिन्यै नमः ॐ कार्यकर्यै नमः ॐ काव्यशास्त्रप्रमोदिन्यै नमः ॐ कामाकर्षणरूपायै नमः ॐ कामपीठनिवासिन्यै नमः ॐ कङ्किन्यै नमः ॐ काकिन्यै नमः ॐ क्रीडायै नमः ॐ कुत्सितायै नमः ॐ कलहप्रियायै नमः ॐ कुण्डगोलोद्भवप्राणायै नमः ॐ कौशिक्यै नमः ॐ कीर्तिवर्धिन्यै नमः ॐ कुम्भस्तन्यै नमः ॐ कटाक्षायै नमः ॐ काव्यायै नमः ॐ कोकनदप्रियायै नमः ॐ कान्तारवासिन्यै नमः ॐ कान्त्यै नमः ॐ कठिनायै नमः ॐ कृष्णवल्लभायै नमः इति महार्णवे काल्यष्टोत्तरशतनामपूजां समर्पयामि